नमो नमः। निर्वृत्तरागस्य गृहं तपोवनम् इति सन्दर्भे निर्वृत्तरागो भवितुं यत् साधनं भवति, यत् संयमनं भवति, तस्य विषये सामान्यतया वक्तुम् अहं प्रयत्नशीलोऽस्मि। पञ्चतन्त्रम् इत्यत्र एकः श्लोकः वर्तते, इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तु इहस्य परिपन्थिनौ। इन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ, इन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत्तु ह्यस्य परिपन्थिनौ। रागः द्वेषः अनयोः दुर्गुणयोः वशे कदापि मनुष्यै न आगन्तव्यम्। रागः द्वेषः, रागः नाम आसक्तिः, इन्द्रियाणां विषयेषु आसक्तिः, यदा आसक्तिः भवति, यदि आसक्तेः अनन्तरं या कामना वर्तते विषयेषु, सा कामना यदि अपूर्णा भवति तदा व्यक्तेः मनसु द्वेषभावः जागृतः भवति। स यः तस्य कामस्य पूर्तिमार्गे बाधकः भवति, बाधिका च भवति, तङ्ताङ् च प्रति द्वेषं करोति, हिंसां करोति, तस्य मनोवृत्तिः तङ्ताङ् वा प्रति न तु उत्तमा भवति, मनुष्यशत्रुता जायते, वैरभावः मनुष्यो जायते। अतः वैरभावस्य कारणं किं, यदि एतादृशः प्रश्नः भवेत् तदा वैरभावस्य कारणत्वेन रागः कथयितुं शक्यते। रागः चेत् भवति तदा द्वेषः समायाति। यदि रागः न भविष्यति तदा द्वेषः न प्रभविष्यति। रागस्य कारणात् एव द्वेषः भवति। शत्रुता कदा भवति, यदा कस्यपि इच्छा अपूर्णा भवति, तदा यदा कस्य इच्छायाः अपूर्तौ यदा अहङ्कारः वर्धते तदा शत्रुता भवति। अस्य अहङ्कारस्य किं कारणं, कामः, कामना वा? अतः कामनायाः दमनं, वशीकरणं करणीयं। यदि कामना वशीभूता भविष्यति, नियन्त्रिता भविष्यति, तदा द्वेषस्य अवसरः न भविष्यति इति। एतौ रागद्वेषौ परिपन्थिनौ अस्माकं विकासस्य, अस्माकं निजजीवने विकासस्य परिपन्थिनौ स्तः। रागः अस्माकं प्रगतेः बाधकः, द्वेषः अपि अस्माकं प्रगतेः, अस्माकं स्थितेः
अस्माकं जीवननिर्वाहश्च बाधकः, अतः उभौ त्यक्तव्यौ. प्रथमं रागः त्यक्तव्यः, तदनन्तरं द्वेषः स्वतः परित्याज्यः भविष्यति. अतः इन्द्रियाणां प्रसन्नतायां कदापि रागद्वेषयोः समाश्रयणं न कर्तव्यं. तयोर्नावसमागच्छेत्, एतयोः वशेन कदापि न आगच्छेत्, कदापि न आगन्तव्यं. यतोहि एतौ विकासस्य परिपन्थिनौ, अस्माकं जीवनस्य परिपन्थिनौ, अस्माकं शान्तेः परिपन्थिनौ, अस्माकं मुक्तेः अपि बाधकौ. अतः कदाचन रागद्वेषः अनयोः वशे न आगच्छत्. अतः परमात्मना भगवता गौतमबुद्धेन संसारस्य कामना, संसारस्य कारणरूपेण कामना एव कथिता. गौतममुनिना न्यायशास्त्रप्रसङ्गे षोडशपदार्थविचारविमर्शे अपि दुःखम् एकं द्रव्यं भवति यत् संसारस्य य जन्मनः कारणरूपेण कथितं. सत्यं कामना जीवनस्य बाधिका अस्ति, प्रगतेः बाधिका अस्ति, एवं न कथितव्या यत् कामना न भवितव्या. सत्कामः, सत्कामना या अस्माकं हिताय भवति सा एव करणीया, अन्या त्यक्तव्या इति अर्थः. गृहं चेत् तपोवनं, तस्मिन् प्रसङ्गे कामनारूपायाः शत्रोः बहिष्करणम् अस्माकं देहमन्दिरात् कर्तव्यमिति वक्तव्यम्. तादृशदेहः स्वस्थो भवति. यः देहः निष्कामः भवति, निर्द्वेषः, द्वेषरहितः भवति, शनैः शनैः व्यवहारे एतत् भवितुम् अर्हति. केचन कथयिष्यन्ति वयं न भगवन्तः, एतादृशम् असाध्यं कार्यं कर्तुं शक्ष्यामः, एवं न सर्वेषु सर्वेषु दिव्यतायाः भावः अस्ति, ऐश्वर्याशक्तिः सर्वेषु विद्यते. सा शक्तिः जागरणीया, चेष्टया, अभ्यासेन, व्यवहारेण सा भवति. मनोवृत्तेः परिवर्तनम् अत्र करणीयं, न भविष्यति एवं न कथनीयं. कश्चित् करोति, अहं कर्तुं न आसक्तः एवं न चिन्तनीयं. शनैः शनैः सर्वैः कामनायाः निर्वापनार्थं चेष्टा करणीया, दैनन्दिने दिनचर्या भवितव्या, परन्तु निष्कामरूपेण, निष्कामरूपेण दिनचर्या कर्तव्या. यादृशी कामना असाध्या, यादृशी कामना अहितकारिणी, तादृशी कामना किमर्थं वयं करिष्यामः? अतः गृहरूपी तपोवने निवासं कर्तुं रागद्वेषरूपौ शत्रौ परित्यक्तव्यौ इति मम अद्य निजविचारः अहं प्रस्तौमि, चिन्तनीयमिति.
नमो नमः सुदिवसः।